श्रीमहाकाली महालक्ष्मी महासरस्वतीस्वरूपश्रीवाराहीदेव्यै नमः ॐ विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोर्तुलां तेजसः प्रभाम् महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महेश्वरी महेश मंगलमांगल्ये शिव शरण्ये त्रयंबके देवी नारायणी नमोस्तुते देव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीमहालक्ष्मीदेव्यै नमः प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवत् ॐ श्रीसरस्वतीयै नमः ॐ महाकाली महालक्ष्मी महा देव्यै नमः दीपं जगत् चक्षुःस्वरूपं च प्राणरक्षणकारणम् प्रदीपं गृह्यतां परमेश्वरी श्रीवाराहीदेव्यै नमः दीपं दर्शयामि शुद्ध आचमनीयं समर्पयामि ॐ क्ली कृष्णाय गोविन्दाय गोपीजनवल्लभाय नमः ॐ पूर्णमदः पूर्णमिदं पूर्णात्पूर्णमुदच्छ्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कस्यचित् दुःखभाग् भवेत् स्वस्ति प्रजाभिह्न परिपालयन्ताम न्यायेन अमार्गेन महीम महीशा गोब्राह्मणे भिह्सुभमस्तु नित्यम् लोकास सुखिनो भवंतु लोकास समस्तास सुखिनो भवंतु